ॐ गङ्गणपतये नमः श्रीगणेशस्तोत्रं नमस्ते विघ्नराजाय भक्तानां विघ्नहारिणे अभक्तानां विशेषेण विघ्नकर्त्रे नमो नमः आकाशाय च भूतानां मनसे चामरेषु ते बुद्धेन्द्रियवर्गेषु त्रिविधाय नमो नमः देहानां बिन्दुरूपाय मोहरूपाय देहीनां तयोरभेदभावेषु बोधाय ते नमो नमः साङ्ख्याय वैविदेहानां संयोगानां निजात्मने। चतुर्णां पञ्चमायैव सर्वत्र ते नमो नमः नामरूपात्मकानां वै शक्तिरूपाय ते नमः आत्मनं तुभ्यं हेरम्बाय नमो नमः महाविष्णु महाविष्णुरूपाय नीतिधारिणं शङ्कराय च सर्वेषां संयोगे गणपायते कर्मणां कर्मयोगाय ज्ञानयोगाय जानतां समेषु समरूपाय लम्बोदर नमस्तु ते स्वाधीनानां गणाध्यक्ष सहजाय नमो नमः तेषां भेदभावेषु स्वानन्दाय च ते नमः निर्मायिकस्वरूपाणां योगाय नमो नमः योगानां योगरूपाय गणेशाय नमो नमः शान्तियोगप्रदात्रेते ते शान्तियोगमयाय च किं स्तौमि तत्र देवेश अतस्त्वं प्रणमाम्यां ततस्त्वं गणनातो वै जगाद भक्तमुत्तमं हर्षेण महता युक्तौ हर्षयन् मुनिसत्तम